अथ बहुरत्नपद्धतिः। मुखबाहूरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः प्रपद्ये पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिम्। मुखबाहूरुपादेभ्यो वर्णान् सृष्टवतः प्रभोः प्रपद्ये पादुकां रत्नैर्व्यक्तवर्णव्यवस्थितिम्। मणिभिः सितरक्तपीतकृष्णैः भवती काञ्चन पादुके विचित्रा। युगभेदविकल्पितं मुरारेः युगपद्धर्शयतीव वर्णभेदम्। नवरत्नविचित्रिता मुरारेः पदयोस्त्वं मणिपादुके विभासि। नवखण्डवती वसुन्धरेव प्रणया जन्मभुवं समाश्रयन्ती। सहसा विनिवेद्य सापराधान् त्वदधीनस्वपदे मुकुन्दपादे। अरुणोपलसक्तमौक्तिकश्रीः स्वयमानेव विभासि पादुके त्वं। बहुरत्नसमुद्भवं मयूखं तव मन्ये मणिपादुके मुरारेः। चरणोपगतं मयूरपिञ्चं मकुटारोहणसाहसं प्रमाष्टुम्। प्रभया हरिनीलमौक्तिकानां विकसन्त्या दिशसीव पादुके त्वं। मधुभिच्चरणारविन्दलक्ष्म्याः स्रजमिन्दीवरपुण्डरीकबद्धाम्। तव माधव पादुके मणीनां प्रभया देवि सितासितारुणानां। वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवरपद्मकाननानि। पृथक्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णां। विहारहेतोरिहरङ्गभर्तुः पादानुषक्तां प्रकृतिं प्रतीमः। तमालनीलद्युतिमिन्द्रनीलैः मुक्तानुविद्धां मणिपादुके त्वाम्। अवैमिरङ्गेश्वरकान्तिसिन्धोः वेलामविश्रान्तगतागतार्हाम्। अवैमिरङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुम्। वज्रेन्द्रनीलव्यपदेशदृश्यं बन्दीकृतं नूनमहस्त्रियामम्। पदस्य गोप्त्री भवती मुरारेः मणिस्पृशा मौक्तिकरत्नभासा। अन्तर्दृशां साञ्जनया मुनीनाम् अनक्तिकर्पूरशलाकयेव। मुक्तामयूखप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः। मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि। विचित्रवर्णां मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिं। मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृशं प्रतीमः। प्रसेदुषी गोत्रभिदः प्रणामैः पुष्णासि पादुके त्वं। मणिप्रभा संवलनापदेशात् प्रायस्तदर्हाणि शरासनानि। शोणाश्मनां तव हरिन्मणिरश्मिभिन्नं बालातपं बलिविमर्दनपादरक्षे। श्यामीकृतं शुकशकुन्तगणप्रवेशात् शङ्के सतां किमपि शालिवनं विपक्वम्। सम्भिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवति मणिपादरक्षे। प्रस्तौतिरङ्गनृपतेश्चरणारविन्दे कस्तूरिका घुसृणचन्दनपङ्कचर्चाम्। आतन्वतीमसुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशा मदनेन्द्रजालम्। वैहारिकीं विविधरत्नमयूखलक्षात् मन्ये समुद्वहसि मोहनपिञ्चिकां त्वम्। रत्नैर्व्यवस्थितसितासितशोणवर्णैः आलोकवद्भिरजः श्रुतिसन्निकर्षैः। द्रष्टुं मुकुन्दचरणावनिमेषदृश्यौ सन्दृश्यसे जननि सम्भृतनेत्रपङ्क्तिः। गारुत्मतान्तरितमौक्तिकपङ्क्तिलक्षात् दूर्वा मधुकरचितं दुरितोपशान्त्यै। मातः स्वयं वहसि मुग्धधियां प्रजानां मङ्गल्यमाल्यमिव माधव पादुके त्वं। रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः। सक्ताचिरं मनसि संयमिनां निवासात्। सूर्येन्दुवह्निमयमण्डलवासनेव। आसक्तवासवशिलाशकलास्त्वदीयाः पद्मासहायपदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमपि भ्रमराभिलीनं पादारविन्दमकरन्दरसप्रवाहम्। अन्तःपुराणि समयेष्वभिगन्तुमेका रङ्गेशितोर्ज्ञपयसीव पदावनि त्वं मुक्तांशुजालमिलनाद्रुचिरैः प्रवालैः बिम्बाधरं स्मितविशेषयुतं प्रियाणाम्। रङ्गेश्वरस्य मृगयोश्चरणावसक्तां रक्षः कपीन्द्रमकुटेषु निवेशयोग्यां मन्ये पदावनि निबद्धविचित्ररत्नां मायामृगस्य रचितामिव चर्मणा त्वाम्। बध्नासि रङ्गपतिविभ्रमपादुके त्वं माया किरातमकुटे नवबर्हमालाम् आकृष्टवासवधनुः शकलैर्मणीनाम् अन्योन्यसङ्घटितकर्बुरितैर्मयूखैः अन्योन्यबन्धुरहरिण्मणिपद्मरागा रङ्गेश्वरस्य चरणावणि राजसे त्वम् आत्मोपमानविभवा चरितार्थयन्ति शैलात्मजा गिरिशयोरिव मूर्तिमेकाम्। तापत्रयप्रशमनाय समाश्रितानां सन्दर्शितारुणसितासितरत्नपङ्क्तिः पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं प्रायः सरोजकुमुदोत्पलकाननानि। देहद्युतिं प्रकटयन्ति महेन्द्रनीलाः शौरे पदाम्बुजरुचिं तव पद्मरागाः अन्योन्यलब्धपरभागतया त्वमीशाम् आभाति कान्तिरपरामणिपादरक्षे। आकीर्णमौक्तिकहरिण्मणिपद्मरागाम् अम्भोजलोचनपदावणि भावये त्वाम् तत्पादविश्रमजुषां श्रुतिसुन्दरीणां वर्णोपधानमिव मौलिनिवेशयोग्यम्। आसन्नवासवशिलाशकलास्त्वदीयाः पद्मेक्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यः प्रसूदयमुना सुभगामवस्थाम्। मुक्तेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्तिदृढे परमपूरुषपादरक्षे मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्खले द्वे। उद्गीर्णगाढतमसो हरिनीलभङ्गाः ताराविशेषरुचिराणि च मौक्तिकानि त्वत्सङ्गमात् सरसिजेक्षणपादरक्षे संयोजयन्ति निशया भवमौलिचन्द्रम्। विष्णोः पदेन घटिता मणिपादुके त्वं व्यक्तेन्द्रनीलरुचिरुज्ज्वलमौक्तिकश्रीः कालेषु दीव्यसि मरुद्भिरुदीर्यमाणा कादम्बिनीव परितः स्फुटवारिबिन्दुः। भासा स्वया भगवतो मणिपादरक्षे मुक्तान्विता मरतकोपलपद्धतिस्ते नित्यावगाहनसहं सकलस्य जन्तोः गङ्गान्वितं जनयतीव समुद्रमन्यम्। सूर्यात्मजा हरिशिलामणिपङ्क्तिलक्ष्यात् त्वां नित्यमाश्रितवती मणिपादरक्षे आदौ जनार्दनपदे क्षणमात्रलग्नाम् आसन्नमौक्तिकरुचा हसतीव गङ्गाम्। पर्यन्तसङ्घटितभासुरपद्मरागाः पद्मोदरभ्रमरकान्तिमुषस्त्वदीयाः त्वत्संश्रयेण चरणावनिशक्रनीलाः पीताम्बरेण पुरुषेण तुलां लभन्ते। शङ्खे पदावनि सदा परिचिन्वती त्वं रङ्गेशितुश्चरणपङ्कजसौकुमार्यम् अग्रे महोभिररुणोपलमौक्तिकानां प्राज्यां विनिक्षिपसि पल्लवपुष्पपङ्क्तिम्। निर्गच्छता चरणरक्षिणि नीयमाना रङ्गेश्वरेण भवती रणदीक्षितेन सूते सुरारिसुभटी नयनाम्बुजानां ज्योत्स्नीं निशामिव सितासितरत्नभासा। मरकतहरिताङ्गी मेदुरा पद्मरागैः अभिनवजलबिन्दु व्यक्तमुक्तापलश्रीः कलयसि पदरक्षे कृष्णमेघप्रचारात् कनकसरिदनूपे शाद्वलं सेन्द्रगोपम्। विरचितसुरसिन्धो विष्णुपादारविन्दात्। समधिकमनुभावं पादुके दर्शयन्ती वलभिदुपलमुक्ता पद्मरागप्रकाशैः परिणमयसि नूनं प्राप्तशोणं प्रयागम्। विविधमणिमयूखैर्व्यक्तपक्षां विचित्रैः जलनिधिदुहितुस्त्वां वेद्मि लीलाचकोरिम्। अनिशमविकलानां पादुके रङ्गभर्तुः चरणनखमणीनां चन्द्रिकामापिबन्तीम्। चरणकमलसेवा सङ्गिनां रङ्गभर्तुः विनयगरिमभाजां वर्जितैरातपत्रैः। पुनरपि पदरक्षे पुष्यसि त्वं सुराणां बहुविधमणिकान्त्या बर्हि पिञ्चातपत्रम्। मरकतरुचिपत्रा मौक्तिकस्मेरपुष्पा स्फुटकिसलय शोभा बासुरै पद्मरागैः। फलमखिलमुदारा रङ्गनाथस्य पादे कलयसि भवती न कल्पवल्लीव काचित्। बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादात् निजशिरसि गिरीशो निक्षिपन् पादुके त्वाम्। स्मरति ललितमन्तर्लालनीयं भवान्याः तरलगणकलापं षण्मुखस्यौपवाह्यम्। विविधमणिसमुत्थैर्व्यक्तमापादयन्तीं दिवसरजनि सन्ध्या यौगपद्यं मयूखैः। उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् अघटितघटनार्हां शक्तिमालोचयामः। सकलमिदमवन्ध्ये शासने स्थापयन्ति मुरमथनपदस्था मौक्तिकादिप्रकारा। प्रकटयसि विशुद्ध श्यामरक्तादिरूपान् फलपरिणतिभेदां प्राणिनां पादुके त्वम्। प्रदिशति मुदमक्ष्णोः पादुके देहभाजां शतमकमणिपङ्क्ति शार्ङ्गिनस्तुल्यवर्णा। परिसरनिहितैस्ते पद्मरागप्रदीपैः घनतरपरिणद्धा कज्जलश्यामिकेव। कलयापि हानिरहितेषु सदा तव मौक्तिकेषु परितः प्रथते। उपरज्यमान हरिणाङ्गतुला हरिपादुके हरिशिला महसा। मरकतपत्रलारुचिरविद्रुमपल्लविता पृथुतरमौक्तिकस्तबकिता निगमैः सुरभिः। उपवनदेवतेव चरणावणिरङ्गपतेः अभिलषतो विहारमभिगम्य पदं स्पृशसि। सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनि त्वदालोके तत्तन्मणिकिरणसम्भेदकलुषे। प्रतिस्रोतो वृत्त्या प्रथितरुचिभेदं न सहते न वाम्भस्वाच्छन्द्यं न मदमरकोटीरमकरः। जनयसि पदावनि त्वं मुक्ताशोणमणिशक्रनीलरुचा। नखरुचिसन्ततिरुचिरां नन्दकनिस्त्रिंश सम्पदं शौरेः। जनयसि पदावनि त्वं मुक्ताशोणमणिशक्रनीलरुचा। नखरुचिसन्ततिरुचिरां नन्दकनिस्त्रिंश सम्पदं शौरेः। इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे बहुरत्नपद्धतिः षोडशी।